दशमस्कन्धः उत्तरार्धः अथ 50तमोऽध्यायः। चैप्टर् रागं माण्डु। श्रीशुक उवाच अस्ति प्राप्तिश्च कंसस्य महिष्यो भरतर्षभ मृते भक्तरि दुःखार्ते ईयतुस्पपितुर्गृहात् पित्रे मगधराजाय जरासन्धाय दुःखिते वेदया चक्रतुः सर्वम् आत्मवैदव्यकारणम् तदत् अप्रियमाकर्ण्य शोकादवीमहीं कर्तुं चक्रे परममुद्यमम् अक्षौहिणीभिः विशत्या विंशत्या तिस्रिभिश्चापि संवृतः यदुराजधानी मथुरान्यरुणत् सर्वतो दिशम् निरीक्ष्य तद्बलं कृष्ण उद्वेलमिव सागरम् स्वपुरं तेन समृद्धं स्वजनं च भयाकुलं चिन्तयामास भगवानधिकारणं तद्देशकालानुगणम् स्वावतार प्रयोजनं मनिष्यामि बलं एतद् विभारं समाहितं मागधेन समानीतं मर्ष्याणां सर्वभूभुजाम् अक्षौहिणीभिः संख्यातं बट अश्वत्थमागधस्तु न हन्तव्यो भूयकृत्याबलोद्यमम् एतदर्थोऽवतारोऽयं भूभारहरणाय मे संरक्षणाय सानूनां कृतोऽन्येषां वधाय च अन्योऽपि धर्मरक्षा देहः सम्प्रीत्य मया विरामायापि अधर्मस्य काले परमवदः क्वचित् एवं ध्यायति गोविन्द आकाशात् सूर्यवर्चसो ततौ उपस्थितौ सद्यः ससूतौ सपरिच्छदौ आयुधानि च दिव्यानि पुराणानि यदृच्छया दृष्ट्वा तानि ऋषिकेशः सङ्कर्षणमताब्रवीत् पश्यार्यव्यसनं प्राप्त यदूनां तु आयातो दयितानि आयुधानि च यानस्थाय जख्येतते व्यसनात् स्वान् समुद्धर एतदर्थं किनो जन्म साधूनामीश्रम कृत तयोर्विंशत्यनीकाख्यं भूमेर्भारन्महाभूतोमेवं सम्मन्त्य दाशार्घो दंशतो रतिनौ पुरात् निर्जग्मतुः स्वायुधाढ्यो बलेन अल्पीयसा वृतो शङ्कं दद्मो विनिर्गत्य ऋगिदारुकसारथिः ततो बुत्सत्परसैन्यानां हृदिवित्राधविर्बधुः तौ आहमागतो वीक्ष्य हे कृष्णपुरुषादम न त्वया योधुमिच्छामि बालेनैकेन लज्जया गुप्तेन हि त्वया मन्दनयोत्स्येया हि बन्धुकन् तव राम इति श्रद्धा युध्यस्व धैर्यवद्वः हित्वा वामच्छरैश्चिन्नं देहं स्वर्या हि मां जहि श्रीभगवानुवाच न वै शूरा निकत्तन्ते दर्शयन्त्येव पौरुषम् न गृह्णीमो वचोराजन् आतुरस्य मुमूर्षतः श्रीशुक उवाच जरासुतस्तु अभिषिध्यमादं बला महाबलोगेन बलीयसा वृणोत् ससैन्ययानध्वजवाजिसारथीं सूर्यानलौ वायुरिवाभ्ररेणुभिः सुपर्णतारध्वजचिह्नितौ रथौ अलक्षयन्त्यो हरिरामयोर्मृदे स्त्रियः पुराट्टालकहन्यगोपुरसमाश्रिताः समुमो सुचार्दिताः हरिः परानीकपयोमुषामुखुशिरीमुखादुम्पणवर्षपीडितम् स्वसैन्यमालोक्य सुरासुरार्चितम् यस्फूर्जयच्छान्दशरासनोत्तमम् गृह्णन् विशङ्गारदसन्ददच्छरान् विकृष्य मुञ्चच्छितबाणपूगान् निघ्नन्दतान् कुञ्जरवाजिपत्तीन् निरन्तरम् यद्बलतालातचक्रम् निर्भिन्न कुम्भाः करिणो निपेतुः अनेकशोष्माशरथा हताश्वद्गजसूतनायकाः पदातयः चित्तमुजोरुकन्दराः सञ्चिद्यमानद्विपदे भवाजिनामङ्गप्रसूताः शतशोऽसृगापगाः उजाहयपूरुषशीर्षकच्छपाः तद्विपद्वीपहयग्रहाकुलाः करोरुमीना नरकेशशैवला धनुस्तरङ्गाः संकुलाः अच्छूरिका वर्तभयानका महामणिप्रवेकाभरणाश्वशर्कराः प्रवर्तिताभिरुभयावहा मृदे मनस्विनां हर्षकरी परस्परं विनिग्धतारी मुसलेन दुर्मदान सहर्ष संकर्षणेन अपरिमेय तेजसा बलं दनङ्गात् दुर्गभैरवं दुरन्तमारं मगधीन्द्रपालिताम् क्षयं प्रणीतं वसुदेवपुत्रयोगो विक्रीडितं तज्जगदीशयोः परम् स्थिति उद्भवान्तं भुवनत्रय यस्य यः समीहते अनन्तगुणस्वलीलया न तस्य चित्रं परपक्षनिग्रहः तथापि वर्त्यानविदस्य वर्ण्यते जग्राहविरतं रामः जरासन्दं महाबलं
अतानीकावशिष्टा सिंहं विभौजसा बध्यमानं मदारातिं पाशैर्वारुणमानुषैः वारयामास गोविन्दः तेन कार्यचिकीर्षया स मुक्तो लोकनाथाभ्यां क्रीडितो वीरसम्पदः तपसे कृतसङ्कल्पो वारितपतिराजभिः वाक्ये पवित्रार्थपदैः नयनैः प्राकृतैरपि स्वकर्णबन्धप्राप्तोऽयं यदुवृस्ते पराभवः हतेषु सर्वानीकेषु नृपो बार्हरतस्तदाया उपेक्षितो भगवता मगदान् दुर्मणाययो मुकुन्दोऽपि यक्षतबलो निस्तीर्णारिबलार्णवः कीर्यमानः कुसुमैः त्रिदशैः अनुमोदितः मातुरैरुपसङ्गम्य विज्वरैः उदितात्मभिः उपगीयमान विजयः सूतमागतवन्दिभिः शङ्खदुन्दुभयो नेदुः भेरीतूर्यान्यनेकषः वीणावेणुमृदङ्गानि पुरं प्रविशति प्रभो सिक्तमार्गां हृष्टजना पताकाभिनलङ्कृतान् निर्गुष्टा ब्रह्मघोषेण कौतुकावत्ततोरणा जीयमानो नारीभिः माल्यदधि अक्षताङ्कुरैः निरीक्ष्यमान सस्नेहं प्रेत्युत्कलितलोचनैः आयोधनगतं पित्तम् अनन्तं वीरभूषणं यदुराजाय तत्सर्वम् आकृतं प्राविशत् प्रभुः एवं सप्तदश कृत्वः तावत्यक्षौहिणीबलः यूधेमागतो राजा यदुभिः कृष्टपालितैः अक्षिन्वन् तद्बलं सर्वं हृष्टयः कृष्टतेजसा तेषु स्वेषु अरीकेषु त्यक्तो यादरिभिर्नृपः अष्टादशमसङ्ग्रामे आगामिनि तदन्तरा नारदः प्रेषितो वीरः यवनः प्रत्यदुष्यत रुरोध मधुरामीत्य त्रिसभिर्म्लेच्छकोटिभिः निलोके च प्रतिद्वन्द्वो वृष्टिशुत्वात्मसंहितान् तं दृष्ट्वा चिन्तयत् कृष्णः सङ्कर्षणथायवान् अहो यदूनां विजिनं प्राप्तं युभयतो महत् यवनोऽयं निरुन्दोऽस्मान् अद्य तावन् महाबलः मागतोऽपि अद्य वा श्वो वा परश्वो वा आगमिष्यति आवयोर्युध्यतोरस्य यद्यागन्तः जराकुतः बन्धून् वदिष्यति अथवा नेष्यते स्वपुरं बलि तस्मादद्य विदास्यामो दुर्गं द्विपददुर्गमम् तत्र ज्ञातिं समादाय यवनं घातयामहे इति सम्बन्ध्य भगवान् दुर्गं 12 योजनम् अन्तः समुद्रे नगरं कृष्णाद्भुतमशीकरत् दृश्यते यत्र हित्वाष्ट्रं विज्ञानं शिल्पनैपुणं प्रत्याचोत्तरवीथीभिः यथा वास्तु विनिर्मितम् सुरद्रुमलता उद्यान विचित्र उपवनान्वितं हेमशृङ्गैः दिव्यस्फटिकैः स्फाटिकाट्टालगोपुरैः राजदारकुटैकोष्ठैः हेमकुम्भैरलङ्कृतैः रत्तकौटैर्गृहैः हैमैः महामरकतस्थलैः वास्तुष्पतीनां गृहैः वलभिश्च निर्मितम् चातुर्वर्ण्यजनाकीर्णं यदुदेव गृहोल्लसत् सुधर्मां पारिजातं च महेन्द्रप्राहिमोदरे यत्र चावस्थितो मर्त्यो मर्त्यधर्मैः न युज्यते श्यामैककर्णान् वरुणो हयान् शुक्लान् मनोजवान् अष्टो निधिपतिकोशान् लोकपालो निजोदयान् यद्यद्भगवता दत्तम् आधिपत्यं सुसिद्धये सर्वं प्रत्यर्पयामासुः हरो भूमिगते नृप तत्र योगप्रभावेन नीत्वा सर्वजनं हरिः प्रजापालेन रामेण कृष्णः समनोन्त्रिणः निर्जगाम पुरद्वारात् पद्ममाले निरायुधः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे दुर्गनिवेशनं नाम 50तमोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।